नीलकण्ठाय नमः। ॐ श्री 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 नीलकण्ठाय नमः। नमामि शमीशान निर्वाणरूपम् विभुं व्यापकं ब्रह्मवेदास्वरूपम् निजं निर्गुणं निर्विकल्पं निरीहम् चिदाकाशमाकाशवासं भजेऽहम् निराकारमोङ्कारमूलं तुरीयम् निराज्ञानगोतीतमीशं गिरीशम् करालं महाकालकालं कृपालम् गुणागार संसारपारं नतोऽहम्। तुषाराद्रिशङ्काशघोरं गम्भीरम् मनोभूतकोटिप्रभाशे शरीरम् स्फुरन्मौलिकल्लोलिनी चारुगङ्गा प्रसदबालबालेन्दुकण्ठे भुजङ्गा चलत्कुण्डलं भ्रूसुनेत्रं विशालम् प्रसन्नाननं नीलकण्ठं दयालम् मृगाधीशचरमाम्बरं मुण्डमालम् प्रियं शङ्करं सर्वनाथं भजामि। प्रचण्डं प्रकृष्टं प्रगल्भं परेशम् अखण्डम् अजं भानुकोटिप्रकाशम् लयशूलनिर्मूलनं शूलपाणिम् भजेऽहं भवानी पतिं भावगम्यम् कलातीत कल्याण कल्पान्तकारी सदा सज्जनानन्ददाता पुरारी चिदानन्द सन्दोह मोहापहारी। मतारी। न यावत् पुमानात्र पादारविन्दम् भजन्ते लोके परे वा नराणाम् न तावत् सुखं शान्ति सन्तापनाशम् प्रसीद प्रभो सर्वभूतादिवासम्। न जानामि योगं जपं नैव पूजा नतोऽहं सदा सर्वदा शम्भुतुभ्यम्। जराजन्मदुःखोगताताप्यमानम् प्रभो पाहि आपन्नमामेष शम्भो। श्रीशिवपञ्चाक्षरस्तोत्रम्। नागेन्द्रहाराय त्रिलोचनाय भस्माङ्गरागाय महेश्वराय नित्याय शुद्धाय दिगम्बराय तस्मै नकाराय नमः शिवाय। मन्दाकिनीशलिलचन्दनचर्चिताय नन्दीश्वरा प्रमथनाथ महेश्वराय मन्दारपुष्पबहुपुष्पसुपूजिताय तस्मै मकाराय नमः शिवाय। शिवाय गौरी वदनाब्जवृन्द सूर्याय दक्षाध्वरनाशकाय श्रीनीलकण्ठाय वृषध्वजाय तस्मै शिकाराय नमः शिवाय। वसिष्ठकुम्भोद्भवगौतमार्य मुनीन्द्रदेवार्चितशेखराय चन्द्रार्कवैश्वानरलोचनाय तस्मै वकाराय नमः शिवाय। यक्षस्वरूपाय जटाधराय पिनाकहस्ताय सनातनाय दिव्याय देवाय दिगम्बराय तस्मै यकाराय नमः शिवाय। पञ्चाक्षरमिदं पुण्यं यः पठेत् शिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते। श्रीमच्छङ्कराचार्यविरचितं श्रीपञ्चाक्षरस्तोत्रं सम्पूर्णम्। श्रीशिवमानसस्तोत्रम्। रत्नैकल्पितमासनं हिमजलै स्नानं च देव्याम्बरं नानारत्नविभूषितं मृगमदामोदाङ्कितं चन्दनं जातीचम्पकबिल्वपत्ररचितं पुष्पं च धूपं तथा दीपं देवदयानिधे पशुपते हृत्कल्पितं गृह्यतां। सौवर्णे नवरत्नखण्डरचिते पात्रे घृतं पायसं भक्ष्यं पञ्चविधं पयोदधियुतं रम्बाफलं पानकं शाकानामयुतं जलं रुचिकरं कर्पूरखण्डोज्ज्वलं ताम्बूलं मनसा मया विरचितं भक्त्या प्रभो स्वीकुरु। छत्रं चामरयोर्युगं व्यजनकं चादर्शकं निर्मलं वीणाभेरिमृदङ्गकाहलकला गीतं च नृत्यं तथा। साष्टाङ्गं प्रणतिस्तुतिर्बहुविधा हेतत्समस्तं मया सङ्कल्पेन समर्पितं तव विभू पूजां गृहाण प्रभु। आत्मा त्वं गिरिजामते सहचरा प्राणः शरीरं गृहं पूजा ते विषयोपभोगरचना निन्द्रा समाधिस्थितिः सञ्चारः पदयो प्रदक्षिणविधि स्तोत्राणि सर्वाङ्गिरो यद्यत् कर्म करोमि तत्तदखिलं शम्भो तवाराधनं। करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वा पराधं विहितं विहितं वा सर्वमेतच्छमस्व जय जय करुणाब्धे श्रीमहादेव शम्भो। जय जय करुणाब्धे श्रीमहादेव शम्भो। जय जय करुणाब्धे श्रीमहादेव शम्भो। श्रीमच्छङ्कराचार्य विरचितं शिवमानसपूजा समाप्तः। श्री शिवषडक्षरस्तोत्रम्। ओंकारबिन्दुसंयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं चैव ओंकाराय नमो नमः। नमन्ति ऋषयो देवा नमन्त्यप्सरसां गणः नरा नमन्ति देवेशं नकाराय नमो नमः। महादेवं महात्मानं महाध्यानपरायणं महापापहरं देवं मकाराय नमो नमः। शिवं शान्तं जगन्नाथं लोकानुग्रहकारकं शिवमेकपदं नित्यं शिकाराय नमो नमः। वाहनं वृषभो यस्य वासुकीकण्ठभूषणं वामे शक्तिधरं देवं वकाराय नमो नमः। यत्र यत्र स्थितो देवः सर्वव्यापी महेश्वरः यो गुरु सर्वदेवानां यकाराय नमो नमः। षडक्षरमिदं स्तोत्रं यः पठेत् शिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते। श्रीद्वादशज्योतिर्लिङ्गस्तोत्रम्। सौराष्ट्रदेशे विशदेतिरं मे ज्योतिर्मयं चन्द्रकलावतंसं भक्तिप्रदानाय कृपावतीर्णं तं सोमनाथं शरणं प्रपद्ये। श्रीशैलशृङ्गे विबुधातिसङ्गे तुलाद्रितुङ्गेऽपि मुदा वसन्तं तमर्जुनं मल्लिकपूर्वमेकं नमामि संसारसमुद्रसेतुम्। अवन्तिकायां विहितावतारं मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्यो परिरक्षणार्थं वन्दे महाकालमहासुरेशं। कावेरिका नर्मदयो पवित्रे समागमे सज्जनतारणाय सदैव मान्धात्रिपुरे वसन्त मोङ्कारमीशं शिवमेकमीढे। पूर्वोत्तरे प्रज्वलिका निधाने सदा वसन्तं गिरिजासमेतं सुरासुराराधितपादपद्मं श्रीवैद्यनाथं तमहं नमामि। यां मे सदङ्गे नगरे तिरम्ये विभूषिताङ्गं विविधैश्च भोगैः सद्भक्तिमुक्तिप्रदमीशमेकं श्रीनागनाथं शरणं प्रपद्ये। महाद्रिपार्श्वे च तटे रमन्तं सम्पूज्यमानं सततं मुनीन्द्रैः सुरासुरैर्यक्षमहोरगाद्ये केदारमीशं शिवमेकमीढे। सह्याद्रिशीर्षे विमले वसन्तं गोदावरीतीरपवित्रदेशे यद्दर्शनात् पातकमासुनाशं प्रयाति तं त्र्यम्बकमीशमीढे। सुतामपर्णी जलराशियोगे निवद्य सेतुं विशिखैरसङ्ख्यैः श्रीरामचन्द्रेण समर्पितं तं रामेश्वराख्यं नियतं नमामि। यं डाकिनी शाकिनिका समाजे निसेव्यमानं पिशितासनिश्च सदैव भीमादिपदप्रसिद्धं तं शङ्करं भक्तहितं नमामि। सानन्दमानन्दवने वसन्त मानन्दकन्दं हृतपापवृन्दं वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। इलापुरे रम्यविशालकेऽस्मिन् समुल्लसन्तं च जगद्वरेण्यं वन्दे महोदारतरस्वभावं घृष्णेश्वराख्यं शरणं प्रपद्ये। ज्योतिर्मयद्वादशलिङ्गकानां शिवात्मनां प्रोक्तमिदं क्रमेण स्तोत्रं पठित्वा मनुज्योतिभक्त्या फलं तदालोक्य निजं भजेच्छ। श्रीलिङ्गाष्टकम्। ब्रह्ममुरारिसुरार्चितलिङ्गं निर्मलभाषितशोभितलिङ्गं जन्मजदुःखविनाशकलिङ्गं तत्प्रणमामि सदाशिवलिङ्गं। देवमुनिप्रवरार्चितलिङ्गं कामदहं करुणाकरलिङ्गं रावणदर्पविनाशनलिङ्गं तत्प्रणमामि सदाशिवलिङ्गं। सर्वसुगन्धिसुलेपितलिङ्गं बुद्धिविवर्धनकारणलिङ्गं सिद्धसुरासुरवन्दितलिङ्गं तत्प्रणमामि सदाशिवलिङ्गं। कनकमहामणिभूषितलिङ्गं फणिपतिवेष्टितशोभितलिङ्गं दक्षसूयज्ञविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं कुङ्कुमचन्दनलेपितलिङ्गं पङ्कजहारसुशोभितलिङ्गं सञ्चितपापविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं देवगणार्चितसेवितलिङ्गं भावैर्भक्तिभिरेव च लिङ्गं दिनकरकोटिप्रभाकरलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् अष्टदलोपरिवेष्टितलिङ्गं सर्वसमुद्भवकारणलिङ्गम् अष्टदरिद्रविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं सुरगुरसुरवरपूजितलिङ्गं सुरवरपुष्पसदार्चितलिङ्गं परात्परं परमात्मकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं लिङ्गाष्टकमिदं पुण्यं यः पठेत् शिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते। श्रीबिल्वाष्टकं त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रयायुधं त्रिजन्मपापसंहारं बिल्वपत्रं शिवार्पणं त्रिशाखैर्बिल्वपत्रैश्च यच्छिद्रैः कोमलैः शुभैः शिवपूजां करिष्यामि बिल्वपत्रं शिवार्पणम्। अखण्डबिल्वपत्रेण पूजिते नन्दिकेश्वरे शुध्यन्ति सर्वपापेभ्यो बिल्वपत्रं शिवार्पणम्। सालग्रामशिलामेकां विप्राणां जातु अर्पयेत् सोमयज्ञमहापुण्यं बिल्वपत्रं शिवार्पणम्। दन्तिकोटिसहस्राणि वाजपेयशतानि च कोटिकन्यामहादानं बिल्वपत्रं शिवार्पणम्। लक्ष्म्यास्तनत उत्पन्नं महादेवस्य च प्रियं बिल्ववृक्षं प्रयच्छामि बिल्वपत्रं शिवार्पणम्। दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहारं बिल्वपत्रं शिवार्पणम्। मूलतो ब्रह्मरूपाय मध्यतो विष्णुरूपिणे अग्रता शिवरूपाय बिल्वपत्रं शिवार्पणम्। बिल्वाष्टकमिदं पुण्यं यः पठेत् शिवसन्निधौ सर्वपापविनिर्मुक्ता शिवलोकमवाप्नुयात्। श्री शिवप्रातः स्मरणस्तोत्रम्। प्रातः स्मरामि भवभीतिहरं सुरेशं गङ्गाधरं वृषभवाहनमम्बिकेशं खट्वाङ्गशूलवरदाभयहस्तमीशं संसाररोगहरमोषधमद्वितीयम्। प्रातर्नमामि गिरिशं गिरिजार्धदेहं सर्गस्थितिप्रलयकारणमादिदेवं विश्वेश्वरं विजितविश्वमनोभिरामं संसाररोगहरमोषधमद्वितीयम्। प्रातर्भजामि शिवमेकमनन्तमाद्यं वेदान्तवेद्यमनघं पुरुषं महान्तं नामादिवेदरहितं च विकारशून्यं संसाररोगहरमोषधमद्वितीयम्। प्रातः समुत्थाय शिवं विचिन्त्य श्लोकत्रयं येनुदिनं पठन्ति ते दुःखजातं बहुजन्मसञ्चितं हित्वा पदं यान्ति तदेव शम्भोः। जटाटवीगलज्ज्वलप्रवाहपावितस्थले गलेवलम्ब्यलम्बिताम्भुजङ्गतुङ्गमालिकां डमड्डमड्डमड्डमन्निनादवड्डमरवयं चकारचण्डताण्डवं तनोतु नः शिवः शिवम्। जटाकटाहसम्भ्रवं भ्रवन्निलिम्पनिर्झरी विलोलबीचवल्लरी विराजमानमूर्धनि धगद्धगद्धगज्ज्वलल्ललाटपट्टपावकी किशोरचन्द्रशेखरे रतिः प्रतिक्षणं मम। धराधरेन्द्रनन्दनी विलासबन्धुबन्धुरस्फुरद्दिगन्तसन्तति प्रमोदमानमानसे। कृपाकटाक्षधोरणी निरुद्धधुर्धरापदे क्वचिद्दिगम्बरे मनो विनोदमेतु वस्तुनि। जटाभुजङ्गपिङ्गलस्फुरत्फणामणिप्रभा कदम्बकुङ्कुमद्रपा प्रलिप्तदिग्वधूमुखे। मदान्तसिन्दुरस्फुरत्वगुत्तरीयमेदुरे मनो विनोदमद्भुतं बिभर्तु भूतभर्तरे। सहस्रलोचनप्रभृत्यशेषलेशशेखरा प्रसूनधूलियोरणी विधूषराङ्घ्रिपीठभुः। भुजङ्गराजमालया निबद्धजाटजूटका श्रिये चिराय जायतां चकोरबन्धुशेखरः। ललाटचत्वरज्वलद्धनञ्जयस्फुलिङ्गभानिपीतिपञ्चसायकं नमन्निलिम्पनायकं। सुधामयूखलेखया विराजमानशेखरं महाकपालिसम्पदे शिरोजटालमस्तु नः। करालभालपट्टिका धगद्धगद्धगज्ज्वलद्धनञ्जयाहुतीकृता प्रचण्डपञ्चसायकै। धराधरेन्द्रनन्दनी कुचाग्रचित्रपत्रका प्रकल्पनैकशिल्पनी त्रिलोचने रतिर्मम। नवीनमेघमण्डले निरुद्धधुर्धरस्फुरत्कुहूनिशीतिनीतमः प्रबन्धबन्धकन्धरः। निलिम्पनिर्झरीधरस्तनोतु कृत्तिसिन्दुरः कलानिधानबन्धुरश्रियं जगद्धुरन्धरः। प्रफुल्लनीलपङ्कजप्रपञ्चकालिमप्रभावलम्बिकण्ठकन्दलीरुचिप्रबन्धकन्धरं। स्मरच्छिदं पुरच्छिदं भवच्छिदं मखच्छिदं गजच्छिदान्तकच्छिदं तमन्तकच्छिदं भजे। अखर्वसर्वमङ्गलाकलाकदम्बमञ्जरीरसप्रवाहमाधुरीव्रजभ्रणामध्रुव्रतम्। स्मरान्तकं पुरान्तकं भवान्तकं मखान्तकं गजान्तकान्धकान्तकं तमन्तकान्तकं भजे। जयत्वदा भ्रविभ्रमा भ्रमद्भुजङ्गमस्वरादुनिग्रमत्क्रमस्फुरत्करालभालहव्यवाट्। धिमिद्धिमिद्धिमिध्वना मृदङ्गतुङ्गमङ्गलध्वनिक्रमा प्रवर्तिता प्रचण्डताण्डवः शिवः। दृशादिचित्रतल्पयो भुजङ्गमौक्तिकस्त्रजो गरिष्ठरत्नलोष्टयो सुहृद्विपक्षपक्षयोः। तृणारविन्दचक्षुषो प्रजामहीन्द्रमेन्द्रयो समप्रवृत्तिका कदा सदाशिवं भजाम्यहम्। कदा निलिम्पनिर्जरे निकुञ्जकोटरे वसन् विमुक्तदुर्मति सदा शिरस्थमञ्जले वहन्। विलोललोललोचनो ललाभलाललग्नका शिवेति मन्त्रमुच्चरन् कदा सुखी भवाम्यहम्। इमं हि नित्यमेवमुत्तमोत्तमोत्तमं स्तवन् पठन् स्मरन् ब्रुवन्नरो विशुद्धमेति सन्ततम्। हरे गुरो सुभक्तिमासु याति नान्यथा गतिं विमोहनं हि देहनां सुशङ्करस्य चिन्तनम्। पूजावसानसमये दशवक्त्रगीतं यः शम्भुपूजनपरं पठति प्रदोषे। तस्य स्थिरां रथगजेन्द्रतुरङ्गयुक्तां लक्ष्मीं सदैव सुमुखीं प्रददाति शम्भुः। शम्भुस्तुतिः। श्रीराम उवाच। नमामि शम्भुं पुरुषं पुराणं नमामि सर्वज्ञमपारभावं। नमामि रुद्रं प्रभुमक्षयं तं नमामि सर्वं शिरसा नमामि। नमामि देवं परमव्ययं तमुमापतिं लोकगुरुं नमामि। नमामि दारिद्र्यविदारणं तं नमामि रोगापहरं नमामि। नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोद्भवबीजरूपं। नमामि विश्वस्थितकारणं तं नमामि संसारकरं नमामि। नमामि गौरीप्रियमव्ययं तं नमामि नित्यं क्षरमक्षरं तं। नमामि चिद्रूपममीयभावं त्रिलोचनं तं शिरसा नमामि। नमामि कारुण्यकरं भवस्य भयङ्करं वापि सदा नमामि। नमामि दातारमभीप्सितानां नमामि सोमे समुमे समादौ। नमामि वेदात्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं। नमामि पुण्यं सदसद्व्यतीतं नमामि तं पापहरं नमामि। नमामि विश्वस्य हिते रतं तं नमामि रूपाणि बहूनि धत्ते। यो विश्वगोप्ता सदसत्प्रणीता नमामि तं विश्वपतिं नमामि। यज्ञेश्वरं सम्प्रतिहव्यकव्यं तथा गतिं लोकसदाशिवो यः। आराधितो यश्च ददाति सर्वं नमामि दानाप्रियमीष्टदेवं। नमामि सोमेश्वरमस्वतन्त्रमुमापतिं तं विजयं नमामि। नमामि विघ्नेश्वरनन्दिनाथं पुत्रप्रियं तं शिरसा नमामि। नमामि देवं भवदुःखशोकविनाशनं चन्द्रधरं नमामि। नमामि गङ्गाधरमी समीढ्या मुमाधवं देववरं नमामि। नमाम्यजादीसपुरन्दरादि सुरासुरेरर्चितपादपद्मं। नमामि देवी मुखवादनानामीक्षार्तमक्षेत्रितयं चैच्छत्। पञ्चामृतैर्गन्धसुधूपदीपैर्विचित्रपुष्पैर्विविधैश्च मन्त्रैः अन्नप्रकारैः सकलोपचारैः सम्पूजितं सोमहं नमामि। श्रीशिवस्तुतिः। वन्दे देवमुमापतिं सुरगुरुं वन्दे जगत्कारणं वन्दे पन्नगभूषणं मृगधरं वन्दे पशूनां पतिं वन्दे सूर्यशशाङ्कवह्निनयनं वन्दे मुकुन्दप्रियं वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवं शङ्करं वन्दे सर्वजगद्विहारमतुलं वन्देन्दकध्वसिनं वन्दे देवशिखापणिं शिशिनिभं वन्दे हरेर्वल्लभं वन्दे नागभुजङ्गभूषणधरं वन्दे शिवं चिन्मयं वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवं शङ्करं वन्दे दिव्यमचिन्त्यमद्वयमहं वन्देर्कदार्पापहं वन्दे निर्मलमादिमूलमनिशं वन्दे मखद्वसिनं वन्दे सत्यमनन्तमाद्यमभयं वन्दे सितान्ताकृतिं वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवं शङ्करं वन्दे भूरथमम्बुजाक्षभिषिकं वन्दे श्रुतेत्रोटकं वन्दे शैलसरासनं फणिगुरुं वन्दे धितूर्णीकरं वन्दे पद्मजसारथिं पुरहरं वन्दे महाभैरवं वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवं शङ्करम्। वन्दे पञ्चमुखाम्बुजं त्रिनयनं वन्दे ललाटेक्षणं वन्दे व्योमगतं जटासुमुकुटं चन्द्राधगङ्गाधरम्। वन्दे भस्मकृता त्रिपुण्ड्रजटिलं वन्द्रेष्टमूर्त्यात्मकं वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवं शङ्करम्। वन्दे कालहरं हरं विषधरं वन्दे मृडं दूर्जटिं वन्दे सर्वगतं दयामृतिनिधं वन्दे निशाहापहम्। वन्दे विप्रसुरार्चिताङ्घ्रिकमलं वन्दे भगाक्षापहं वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवं शङ्करम्। वन्दे मङ्गलराजतान्द्रिनिलयं वन्दे सुराधीश्वरं वन्दे शङ्करमप्रमेयमतुलं वन्दे यमद्वेषिणं। वन्दे कुण्डलिराजकुण्डलधरं वन्दे सहस्राननं वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवं शङ्करम्। वन्दे हंसमतीन्द्रियं स्मरहरं वन्दे विरूपेक्षणं वन्दे भूतगणेशमव्यमयहं वन्देऽर्थराजप्रदं वन्दे सुन्दरसौरभेयगमनं वन्दे त्रिशूलायुधं वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवं शङ्करम्। वन्दे सूक्ष्ममनन्तमाध्यमभयं वन्देऽन्धकारापहं वन्दे फूलननन्दिभृङ्गविनतं वन्दे सुपार्णावृतं वन्दे शैलसुतार्धभागवपुषं वन्दे भयं त्र्यम्बकं वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवं शङ्करम्। वन्दे पावनमम्बरात्ममविभं वन्दे महेन्द्रेश्वरं वन्दे भक्तजनाश्रयामरतरुं वन्दे नताभीष्टदम्। वन्दे जहनसुताम्बिकेशमनिशं वन्दे गुणाधीश्वरं वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवं शङ्करम्।